त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव। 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 त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा। हनुमान् यत्नमास्थाय दुःखक्षयकरो भव।